ं श्रीरुद्रकवचम् अस्य श्रीरुद्रकवचस्तोत्रमहामन्त्रस्य दूर्वासा ऋषि अनुष्टुप् चन्द त्र्यम्बकरुद्रो देवतां ॐ बीजं ह्रीं शक्ति क्रों कीलकम् मम मनोभीष्टसिद्ध्यदे जपे विनियोग ह्रामित्यादिषड् दीर्घैष्वडङ्गन्यासा जानम् शान्तं पद्मासनस्थं स्यदरमकुटं पञ्चवक्त्रं त्रिनेत्रं शूलं वज्रं च खड्गं परसुमभयदं दक्षभागे वहन्तम् नागं पाशं च घण्टां प्रलयहुतवहं साङ्कुशं वामभागे नानालङ्कारयुक्तं स्फटिकमनिबं पार्वतीशं नमामि दूर्वास उवाचां प्रणम्य शिरसा देवं स्वयं परमेश्वरम् एकं सर्वगतं देवं सर्वदेवमयं विभुं रुद्रवर्म प्रवक्ष्यामि अङ्गप्राणस्य रक्षये अहोरात्रमयं देवं रक्षार्थं निर्मितं पुरा रुद्रो मे चाग्रता पातु पातु पाश्वौ हरस्तदा शिरो मे ईश्वर पातु ललाटं नीललोहिता नेत्रयोस्त्र्यम्बक पातु मुखं पातु महेश्वर कन्नयोः पातु मे श्यम्भुन्नासिकायां सदाशिव वागीशः पातु मे जिह्वा मोष्टा पात्वं विकापति श्रीकण्ठः पातु मे ग्रीवां बाहुश्चैव पैनाकदृत् हृदयं मे महादेवा ईश्वरो व्यात् स्तनान्तरं नाभिङ्कटिं सवक्षश्च पातु सर्वभुमापति बाहुमध्यान्तरं चैव सूक्ष्मरूपः सदा शिव सर्वं रक्षतु सर्वेसो गात्राणि च यदा क्रमं वज्रशक्तिधरं चैव पाशाङ्कुशधरं तदा गण्डशूलधरं नित्यं रक्षतु त्रिदशेश्वर प्रस्थानेषु पदे वृक्षमूले नदीतटे संज्ञायां राजभवने विरूपाक्षस्तु पातु मां शीतोष्णादकालेषु तुहिनद्रुमकण्टके निर्मनुष्ये समे मार्गे त्राहि मां वृषभध्वज इत्येतद् पवित्रं पापनाशनं महादेवप्रसादेन दुर्वासो मुनिकल्पितं ममाख्यातं समासेन न भयं विन्दति क्वचित् प्राप्नोति परमारोग्यं पुण्यमायुष्यवर्धनम् बीज्यादि लभते विद्यां धनादि लभते धनं कन्यादिलभते कन्यां न भयं विन्दते क्वचित् अपुत्रो लभते पुत्रं मोक्षादिमोक्षमाप्नुयात् त्राहि त्राहि महादेवा त्राहि त्राहि त्रयीमया त्राहि मां पार्वतीनादा त्राहि मां त्रिपुरान्तका पाशं कट्वाङ्गदिव्यास्त्रं त्रिशूलं रुद्रमेव चां नमस्करोमि देवेशा त्राहि मां जगदीश्वरा शत्रुमज्जे सभामज्जे ग्राममज्ये गृहान्तरे गमनागमने चैवत्राहि मां भक्तवत्सला त्वं चित्तं त्वं मानसं च त्वं बुद्धिस्त्वं परायणं कर्मणा मनसा चैव त्वं बुद्धिश्च यदा सदा ज्वरभयं चिन्धि सर्वज्वरा भयं चिन्दी ग्रहभयं चिन्दी सर्वशत्रून्निवच्चपि सर्वव्याधिनिवारकम् अस्य रुद्रलोकं स गच्छति श्रीरुद्रलोकं स गच्छोन्नम इति श्रीस्कन्दपुराणे दुर्वासः प्रोक्तं श्रीरुद्रकवचम्